नमस्कृत्य धर्मान् वक्ष्ये सनातनान् एतद्वः कथितं विप्राशोत्सरितमद्भुतं भविष्टुराणाम् अत्र संकीर्तः साक्षात् सभापो हरे नारायणेषु भगवान् सात्वताम्पतिः अत्र परं गुह्यं जगतः प्रभवापि ज्ञानं धर्माख्यां प्रोक्तं विज्ञानसमितं तियोगस्साख्यातो वैराग्यं जगदाश्रयं पारीक्षितमुपाख्यानं नारदाख्यानं राजोपवेश्वराजरसरिक्षितः सुखस्य भ्रमरसवस्य संवादसरीक्षितः योधरणयोत्क्रान्तिः समनारदायो अवतारानुगीतं च सर्गः प्राधानिको कृतः विरोधवसंवादः प्राणसीतापुरुषसंस्थितिः तथा प्राकृतिकसर्गः सप्तवैकासये ततो ब्रह्मसम्भूतिर्विराजः पुरुषोत्तमः कालस्य स्थूलस्य गतेः पद्मभवः उद्धरणीं हिरण्याक्षवदो यथा ऊर्ध्वतिर्यक् अवाक्सर्गो सर्गस्तथैव अर्धनारीनरस्याथ यतस्मात् मनोः स्वरूपचयास्त्रेण गणपत्नीनां कर्तमस्य प्रजातेः अवतारुगवत कपिलस्य महात्मना देहूत्यस्य संवादः कपिलेन धीमता नवब्रह्मसमुद्रजगत्सन्द्रोपचरितसात्कृतो प्रणीनबर्हिषा नारदसंस्तनप्रयभं द्विजः नाभेसरितविश्वस्य भरतस्य समुद्राणां गिरिनद्योपवनं ज्योतिश्चक्रसंस्थां पातालनरकस्थितिः अष्टस्य निधनं द्वितीयः दैतीश्वरस्य चर्यं प्रह्लादस्य महात्मनः अनन्तरानुगतं गजेन्द्रस्य विमोक्षणम् अन्वन्तरावतारः स विष्णुरहस्यदयः कौरवं धानन्दरं मास्य वामनं जगत्पतेः निरोधमदनं तदम्ते दिवसां देवासुरमहायुद्धं संकिर्तनम् इक्ष्वाकुजन्म तद्वंशद्युम्नस्य महात्मनः इलोपाख्यानमत्रोक्तं तारोपायमेव च सूर्यं सार्वधनं साधारणनिगादयः सुगन्यं च सर्यारेकागुस्तस्य धीमदः खड्वाङ्गस्य मान्धातो सौभरे सौन्द्रस्य सरितकिलितमहं निरङ्गपरित्यगो जनगानां च सम्भव रामस्य वरस्य नक्षत्रकरणं भुवा ऐलस्य सोमवंशस्य यात्रेणवसस्य च भरतस्यापि सन्दन्तस्तुतस्य ययातिरिष्टभूतस्य यदरो वंशो निरुदितः तत्रावतीर्णो भगवान् कृष्णाक्षजगदीश्वरः वसुदेवः ततोवृत्तिसर्वकुले तस्य कर्माण्यपाराणि कृतन्यस्फुरत्विषा पूतनास्पयापान् सकटोत्साटनं शिशोः निस्पेस्तदेव भगवत्स्योः तेनुकस्य सह भ्रातुर्बस्य संशया गोपालं च परित्राणं दाना आग्ने परिशर्वतः तवनयस्य महाहिरणं दक्षिणं प्रदर्यातु कन्यानामिव तुष्णो जुगप्रदे प्रसादो एकपत्नी प्राणां सानुतापनवदधारणं सक्र स्वयेन कृष्णो गुरो कृतमोद्धवरामाभ्यां युतेन हरिणाद्विजाः सैन्यस्य बहुसुपदा घातनमेव निन्दस्यस्तल्यानिसनं दानपारिजातस्य सुधर्मास्यालयात् उपन्याहरमिति दुशतो हरेः अस्य जृम्भणं युतेन सग्रन्नं राज्योति महत्वा महात्मंसपदस्ते वाराणस्यासहनं आरावतरणं संवादो वासुदेवसावता यत्राद्विद्या हिला प्रोकाधर विनिर्णय ततो मलपरित्याग आत्मयोगाभावत युगलक्षणवृत्तिस्सा कलौ नृणां उपप्लवा चतुर्विध संप्रणय उत्पत्तिस्त्रिविधा तथा देहत्यागसराजरश्रेष्ठा तस्य धीमन्तः प्रणय मार्कण्डेयस्य
पुरुषविन्यास सूर्यस्य जगदात्मना इति श्रेष्ठाय प्रेष्ठामि वा लीलावतार कर्माणि कृतानि सर्वसा पतितस्खलित सर्वक्षुत्वा वशो ब्रुवन् हरये नमैत्युच्चरमुच्चरे सर्वपातका संकीर्त्यमानो भगवानन्द श्रुतानुभावो व्यसनं पुंसां भविष्य चित्तं विदनोत्यशेषं यथा तमोर्को भ्रमिपति वाता वृषागिरस्थाय सुतीरसद्गदा न कथ्यते यद् भगवान् अदोक्षजा तदेव सत्यं तथैव मङ्गलं तदेव पुण्यं भगवति गुणोदयं तदेव रम्यं रुचिरं नवं नवं तदेव सन्मनसो महोत्सवं तदेव सो कारणवसो सन्द्रिणां यदुत्तमश्लोकयसो नुगीयते न तदवचश्चित्रपदं हरिर्यसो जगत्पवित्रं प्रगृणीतर्हि चिद तद्वांशतीर्थं न तु हंससेवितं यत्र चुतस्तत्र हि साधवो मलाः स वाग्विसर्गो जनतागसंलभो यस्मिन् प्रति श्लोकमबध्यवत्यमे नामानन्दरे सङ्गीतानि यच्छृण्वन्ति गायन्ति गृह्णन्ति साधव नस्क्रियमप्यच्युतभाववर्जितं न शोभते ज्ञामलं निरञ्जनं कुतः पुनः सस्वतभद्रमीश्वरे नैहरपितं कर्म यदप्यनुत्तमं यशश्रियामि अपरिश्रमः परो वर्णाश्रमाचार तपश्रुतादिषु अविस्मृति श्रीधरपादपद्मयुर गुणानुवादश्रवणाभिर्हरेः अविस्मृति कृष्णपदारविन्दयोः शृणोत्य भद्राणि स्मं तनोति च सत्त्वस्य शुद्धिं वरं ज्ञानं च विज्ञानविरागयुक्तं यूयं नारायणं देवमदेवमीशा मदस्त्रभावा भजता विवेश्य अहं च संस्मारित आत्मतत्त्वं श्रुतं पुरा मे परमर्षि वक्त्रात् प्रायोपपेशे नृपते परीक्षिता सदा श्रीणां महतां च शृण्वताम् एतद्वकरितं विप्राकथनीयोरुकर्मणां माहात्म्यं वासुदेवस्य सर्वास्वविनाशनं य एवं श्रावयन् नित्यं यामक्षणमनन्यदि श्रद्धावान् यो नु शृणुयात् पुनात्यात्मानमेव सः द्वादश्याम् एकादश्यां वा शृण्वन्नायुष्यवान् भवेत् पठत्य न स्मरन् प्रयतस्ततो भवत्यपातके पुष्करे मथुरायां च द्वारवत्यां यतात्मवान् उपवस्य समितामेतां पठित्वा मुच्यते भयात् देवता मुनयः सिद्धा पितरो मनवो नृपा यच्छन्ति कामान् गृह्णतः शृण्वतो यस्य कीर्तनात् यचो यदं सामानि द्विजोदित्यान् विन्दते मधुकुल्यापयकुल्यास्तदफलं पुराणसंहिता एतामदित्या प्रयतो द्विजा प्रोक्तं भगवता यत्तु तत्पदं परमं व्रजेत विप्रोदित्याप्नुयात् प्रज्ञां राजन्योरुदिमेखलां वैश्योनिधिपतित्वं च सूत्राशुद्धि तपातकात् कलिमल संहति कालनोऽखिलेशो हरितरत्र न गीयते ह्यभीक्ष्णं यत् पुनर्भगवान् अशेषमूर्ति पठितोऽनुपदं कथा प्रसङ्गैः तमहमजमनन्तमात्मा तत्त्वं जगदुदयस्थिति संयमात्मशक्तिं द्युपतिभिः अजशक्र शङ्करादिर्दुरवसितस्तवमच्युतं नतोऽस्मि उपचितनवशक्तिभिः स्वात्मा न्युपरचितस्थिरजङ्गमालयाय भगवत उपलब्धिमात्रधाम्ने सुरऋषभाय नमः सनातनाय स्वसुखनिवृतचेदास्तद्विदस्तान्यभावो त्यजितरुचिरलीला कृष्णसारस्तदीयं व्यसनुतकृपयास्तत्त्वदीपं पुराणं तमखिलप्रजिनग्नं व्याससूनुं नतोऽस्मि। जय जय श्रीमद्भागवते महापुराणे पारमहंससंहितायां द्वादशस्कन्धे द्वादशस्कन्धार्थनिरूपणं नाम द्वादशोत्सव। हरये नमः। श्रीकृष्ण गोविन्द हरे मुरारे नाथ नारायण वासुदेव अनन्त वैकुण्ठ मुकुन्द कृष्ण गोविन्द दामोदर माधवेदि सुत उवाच यं ब्रह्मा वरुणेन्द्र रुद्र मरुतः स्तुवन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदि गायन्ति यं सामगा ध्यानावस्थितगतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। पृष्ठे भ्राम्यदमन्दमन्दरगिरिग्रावाग्रकण्डूयनान् निद्रालोः कमठाकृत भगवता श्वासानिलः पान्तु वः यत्संस्कारकलानुवर्तनवसाद्वेलानिभिनां वसां यातायातमतन्द्रितं जलनिधिर्नाद्या विश्राम्यते। पुराणसङ्ख्यासम्भूतिमस्य वाच प्रयोजने दानं दानस्य माहात्म्यं पाठादेश निबोधत।
ब्राह्मं दशसहस्राणि पाद्मं पञ्चोनषष्टिजा श्रीवैष्णवं त्रयोविंशच्चतुर्विंशति सैवकं दशाष्टौ श्रीभागवतं नारदं पञ्चविंशति मार्कण्डौ नवान्नं च दशपञ्च चतुःशतं चतुर्दश भविष्यंस्य तथा पञ्चशतानि च दशाष्टौ ब्रह्मवैवर्तं लिङ्गमेकादशैवतु चतुर्विंशतिपाराहमेकाशीतिसहस्रकं स्कान्दं शतं तथा सैकं वामनं दशकीर्तितं कौर्मं सप्तदशाख्यातं मात्स्यं तत्तु चतुर्दश एकोनविंशत्सौ ब्रह्माण्डं द्वादशैवतु एवं पुराणसन्दोहः चतुर्लक्ष्य उदारित तत्राष्टादशसहस्रं श्रीभागवतमिष्यते इदं भगवता पूर्वं ब्रह्मणेनाभिपङ्कजे स्थिताय भीताय कारुण्यात् सम्प्रकाशितम् आदिमध्यवसानेषु वैराग्याख्यानसंयुतं हरिलीला कथा प्रातामृतानन्दितसत्पुरं सर्ववेदान्तसारं यद्ब्रह्मात्मैकत्वलक्षणं वस्तुद्वितीयं तन्निष्ठं कैवल्यैकप्रयोजनं पृष्ठपद्यां पौर्णमास्यां हेमसिंहसमन्वितं तथातियो भागवतं स याति परमां गतिं राजन्ते तावदन्यानि पुराणानि शतां घटे यावन्न दृश्यते साक्षात् श्रीमद्भागवतं परं सर्ववेदान्तसारं हि श्रीभागवतमिष्यते तदृशतृप्तस्य नान्यत्र स्याद्रति क्वचित् निम्नगानमेधा गङ्गादेवानामच्युतो यथा वैष्णवानां शम्भो पुराणानामिदं तथा क्षेत्राणां सैव सर्वेषां यथा काशीयनुत्तम तथा पुराणप्रातानां श्रीमद्भागवतं द्विजाः श्रीमद्भागवतं पुराणममलं यद्वैष्णवानां प्रियं यस्मिन् पारमहंसमेकममलं ज्ञानं परं गीयते तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तत्शृण्वन् विपठनविचारणपरो भक्त्या विमुच्यन्नर तस्मै येन विभासितोऽयमतुलो ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिण योगीन्द्राय तदात्मनाथ भगवदराताय कारुण्यतस् तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि नमस्तस्मै भगवते वासुदेवाय साक्षिणे कैदं कृपया कस्मै व्यासचक्षे मुमुक्षवे योगीन्द्राय नमस्तस्मै सुखाय ब्रह्मरूपिणे संसार सर्वद्रष्टं यो विष्णुराता ममो मुचदा भवे भवे यथा भक्तिपादयोस्तव जायते तथा कुरुष्व देवेश नादस्त्वं नो यथा प्रभो नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनस्तं नमामि हरिं परम् सबैजनाले हात जोड्नुस् त एकचोटि म भन्छु पछाडि हजुरहरूले भन्नुस् है ओम भवे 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 यथा भक्तिः पादयोस् तव जायते तथा कुरुष्व देवेश नाथ त्वं नो यतः प्रभो नाम संकीर्तनं यस्य सर्वपाप प्रणाशनं प्रणामो दुःखशमनस् तं नमामि हरिं परम् श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशशास्त्रं पारमहंस्यां संहितायां द्वादशस्कन्धे त्रयोदशोत्सवहरे नमो जन्माद्यस्य यतोऽन्वयादिततस्सार्थेषु विज्ञस्वराट् तेने ब्रह्महृदायादिकवये मुह्यन्ति यत्सूरया तेजो वारिमृतां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तग्वागं सत्यं परं धीमहि भक्तवत्सल भगवान को श्री कृष्ण गोविंद हरे मुरारे नाथ नारायण वासुदेव कृष्ण गोविंद हरे मुरारे नाथ नारायण वासुदेव कृष्ण गोविंद